इस कार्यक्रम के पुण्यार्जक हैं गुणायतन परिवार। गुणायतन परिवार द्वारा भोपाल में बड़ी सार्थक पहल की गई है, जिसमें बच्चों को संस्कार युक्त और गुणवत्तापूर्ण शिक्षा देने का मौका मिल रहा है। ये बच्चों की व्यवस्था की गई है, जिसमें 6वीं 7वीं के बच्चे इस साल लिए जाएंगे और 11वीं 12वीं और सीए फाउंडेशन के बच्चों को यहाँ रखा जाएगा। ये मेधावी छात्रों को प्रावीण्य के आधार पर उसे प्रविष्टि मिलेगी। पूरे देश भर से प्रविष्टि आएगी। प्रत्येक कक्षा में मात्र 30-30 बच्चों का ही चयन होगा और चयनित बच्चे वे होंगे जो अपनी प्रतिभा के बल पर चुने जाएंगे और उनको एक प्रकार की स्कॉलरशिप दी जाएगी। ये छात्रवृत्ति के तहत पढ़ेंगे। गुणायतन के समाज कल्याण की दिशा में एक बहुत अच्छी पहल है और ये सार्थक पहल है। इसकी शुरुआत भोपाल से हो रही है। ये भोपाल वालों के लिए बहुत गौरव का विषय है। इसके लिए गुणायतन के साथ विद्यासागर इंस्टीट्यूट और सेज और एपीटी, इन तीनों को भी मैं बहुत बहुत आशीर्वाद देता हूँ। एक आदर्श और व्यवस्थित दिनचर्या का लक्ष्य प्राप्ति में बहुत बड़ा योगदान होता है। सिद्धाय नमः। ओम नपुंसकवेद कषाय कर्म रहित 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 सिद्धाय नमः। ओम नपुंसकवेद कर्म रहित सिद्धाय नमः। मौनी कर्म नष्ट हो गया। हे भगवान, इतनी जल्दी नष्ट हो जाता तो हम भी आपकी जगह पहुंच जाते। भावना भाव चारों ज्ञानावरण दर्शनावरण वेदिनी मोहिनी चार चले गए। अब है आयु कर्म। भावना भाव, हे भगवान जल्दी ये कर्म नष्ट हो ताकि हम आवागमन के चक्र से सदा सदा को मुक्त हो सके। ओम नी आयुष कर्म मुक्त सिद्धाय नमः। ओम नीम आयुष कर्म मुक्त सिद्धाय नमः। ओम ह्रीं आयुष्य कर्म मुक्त सिद्धाय नमः। ओम ह्रीं आयुष्य कर्म मुक्त सिद्धाय नमः। ओम ह्रीं आयुष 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 कर्म मुक्त सिद्धाय नमः। ये आयु कर्म खूंटे की तरह, जैसे कोई खूंटा से बन जाए तो उसी से बंधा रह जाता है, ऐसी जो आयु है वो हमें भाव विशेष में रोके रखती है। हम मनुष्य हैं, मनुष्य आयु का उदय जब तक है तभी तक मनुष्य भाव में टिक सकेंगे। ओम ह्रीं नरकायुष कर्म मुक्त सिद्धाय नमः। ओम ह्रीं नरकायुष कर्म मुक्त सिद्धाय नमः। ओम ह्रीं नरकायुष्य कर्म मुक्त सिद्धाय नमः। ओम ह्रीं नरकायुष्य कर्म मुक्त सिद्धाय नमः। ओम ह्रीं नरकायुष कर्म मुक्त सिद्धाय नमः। ओम ह्रीं नरकायुष कर्म मुक्त सिद्धाय नमः। ओम ह्रीं नरकायुष कर्म सिद्धाय नमः। ओम ह्रीं नरकायुष कर्म सिद्धाय नमः। ओम ह्रीं नरकायुष कर्म मुक्त सिद्धाय नमः। ओम तिर्यगायुष कर्म मुक्त सिद्धाय नमः। ओम तिर्यगायुष कर्म मुक्त सिद्धाय नमः। ओम ह्रीं तिर्यगायुष्य कर्म मुक्त सिद्धाय नमः। ओम ह्रीं तिर्यगायुष्य कर्म मुक्त सिद्धाय नमः। ओम ह्रीं तिर्यगायुष कर्म मुक्त सिद्धाय नमः। ओम ह्रीं तिर्यगायुष कर्म मुक्त सिद्धाय नमः। ओम ह्रीं तिर्यगायुष्य कर्म मुक्त सिद्धाय नमः। ओम ह्रीं तिर्यगायुष्य कर्म मुक्त सिद्धाय नमः। ओम ह्रीं तिर्यगायुष कर्म मुक्त सिद्धाय नमः। ओम ह्रीं मनुष्यायुष कर्म मुक्त सिद्धाय नमः। ओम ह्रीं मनुष्यायुष कर्म मुक्त सिद्धाय नमः। ओम ह्रीं मनुष्यायुष्य कर्म मुक्त सिद्धाय नमः। ओम ह्रीं मनुष्यायुष्य कर्म मुक्त सिद्धाय नमः। ओम ह्रीं मनुष्यायुष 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 कर्म मुक्ति सिद्धाय नमः। ओम ह्रीं मनुष्यायुष कर्म मुक्त सिद्धाय नमः। ओम ह्रीं देवायुष कर्म मुक्त सिद्धाय नमः। ओम ह्रीं देवायुष कर्म मुक्त सिद्धाय नमः। ओम ह्रीं देवायुष्य कर्म मुक्त सिद्धाय नमः। ओम ह्रीं देवायुष्य कर्म मुक्त सिद्धाय नमः। ओम ह्रीं देवायुष कर्म मुक्त सिद्धाय नमः। ओम ह्रीं देवायुष कर्म मुक्त सिद्धाय नमः। ओम ह्रीं देवायुष्य कर्म मुक्त सिद्धाय नमः। ओम ह्रीं देवायुष्य कर्म मुक्त सिद्धाय नमः। ओम ह्रीं देवायुष कर्म मुक्त सिद्धाय नमः। अब नाम कर्म बचा, इसके 93 भेद है। नाम कर्म का काम चित्रकार की तरह है। जैसे एक चित्रकार छोटे बड़े सुंदर असुंदर अनेक प्रकार के रूप बनाता है, ऐसे ये नाम कर्म हमारा शरीर, हमारी इंद्रियों की संरचना, हमारी चाल ढाल बोली, हमारे अंग प्रत्यंग, हमारा रूप, हमारा सौष्ठव, सब कुछ इस नाम कर्म का परिणाम है। तो ये नाम कर्म के 93 भेद हैं जिनका हम कर्म से अर्घ चढ़ाएंगे। नाम कर्म रहित सिद्धाई की जगह नाम कर्म रहिताय नमः बोलेंगे। सिद्धाई छोड़ देंगे और नाम कर्म रहिताय बोल देंगे तो गे बनेगा, आनंद आएगा। ओम ह्रीं नाम कर्म रहित सिद्धाय नमः। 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 ओम ह्रीं नारगति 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 नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं तेरी अगति नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं तेरी अगति नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं त्रियगति नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं त्रियगति नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं तेरी अगति नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं तेरी अगति नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं तेरी अगति नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं तेरी अगति नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं तेरी अगति नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं मनुष्य गति नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं मनुष्य गति नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं मनुष्य गति नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं मनुष्य गति नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं मनुष्य गति नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं मनुष्य गति नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं मनुष्य गति नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं मनुष्य गति नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं मनुष्य गति नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं देव गति नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं देव गति नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं देव गति नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं देव गति नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं देव गति नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं देव गति नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं देव गति नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं देव गति नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं देव गति नाम कर्म रहित सिद्धाय नमः। देखिए हमारे शरीर है, 5 प्रकार का शरीर है। औदारिक शरीर, वैक्रिक शरीर, आहारक शरीर, तेजस शरीर, कार्बन शरीर। जिसमें हम लोगों का जो स्थूल शरीर इसको बोलते हैं औदारिक शरीर। देवों और नारकियों का जो स्थूल शरीर होता है उसको बोलते हैं वैक्रिक शरीर। और आहारक शरीर एक विशिष्ट शरीर होता है जो हृदयधारी मुनिराजों के शंका समाधान के लिए निकलता है, वो सूक्ष्म शरीर है। और तेजस और कार्बन शरीर अत्यंत सूक्ष्म शरीर है जो हमारे शरीर में ऊष्मा ऊर्जा प्रकाश उत्पन्न करता है, उसको बोलते हैं तेजस शरीर। और कार्बन शरीर हमारे संस्कारों का शरीर। तो हर प्राणी के अंदर औदारिक, तेजस और कार्बन, ये तीन शरीर या एक स्थूल शरीर, दो सूक्ष्म शरीर तो होते ही हैं। इन शरीर का जो निर्माण करता है उनका नाम है शरीर नामकर्म। शरीर के योग पुद्गल परमाणुओं में जो बंधन बनाते हैं उसका नाम है शरीर बंधन नामकर्म। और उनमें जो कॉम्पैक्शन करते हैं, उनको घनीभूत करते हैं, इसको बोलते हैं संघात नामकर्म। तो 5 शरीर, 5 बंधन और 5 संघात का हमने अर्घ चढ़ाया। अब है संस्थान, यानी हमारे शरीर की आकृति। भगवान जैसी आकृति को बोलते हैं समचतुरस संस्थान, सुंदर, सुडौल, सानुपातिक शरीर। दूसरा है नेग्रोध परिमंडल, भटके वृक्ष की तरफ ऊपर का हिस्सा चौड़ा, नीचे सकरा, इसको नेग्रोध बोलते हैं। तीसरा बल्मीक संस्थान, या जिसको स्वाति संस्थान भी बोलते हैं, नीचे चौड़ा ऊपर की तरफ सकरा जिनका शरीर हो उसको बोलते हैं बल्मीक संस्थान। चौथा है वाम कुब्जक संस्थान, कुबड़े की तरह जो शरीर बनता है उसको बोलते हैं कुब्जक संस्थान। वामन बौने का आकार दे, जिसमें हाथ पांव छोटे और धड़ बड़ा हो, उसको बोलते हैं वामन संस्थान। और हुंडक संस्थान, जो चित्र विचित्र टेढ़ा मेढ़ा शरीर बनाए उसको बोलते हैं हुंडक संस्थान। हम आगे सभी संस्थानों का अर्घ चढ़ाएंगे। आप लोगों की तंद्रा टूटे, उत्साह जगे, इसके लिए अब आपको आगे के 8 अर्घ करताल के साथ सबको बजाना है। हाथ ऊपर करके करताल करना है। खड़े होकर के भी कर सकते हैं, बैठ के भी कर सकते हैं, ताकि आपकी एक्सरसाइज हो और आप चैतन्य बने रहें, क्योंकि अभी गाड़ी 9 बजे के पहले रुकने वाली नहीं है। चलिए। ओम ह्रीं बल्मीक संस्थान कर्म रहित सिद्धाय नमः। ओम ह्रीं बल्मीक संस्थान कर्म रहित सिद्धाय नमः। ओम ह्रीं बल्मीक संस्थान कर्म रहित सिद्धाय नमः। ओम ह्रीं वाल्मीकि संस्थान कर्म रहित सिद्धाय नमः। वाल्मीकि नहीं, बल्मीक। ओम ह्रीं बल्मीक संस्थान कर्म रहित सिद्धाय नमः। ओम ह्रीं बल्मीक संस्थान कर्म रहित सिद्धाय नमः। ओम ह्रीं बल्मीक संस्थान कर्म रहित सिद्धाय। तालियां। ओम ह्रीं बल्मीक संस्थान। ओम ह्रीं बल्मीक संस्थान कर्म रहित सिद्धाय नमः। ओम ह्रीं कुब्जक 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 संस्थान। ओम ह्रीं कुब्जक संस्थान कर्म रहित सिद्धाय नमः। ओम ह्रीं कुब्जक संस्थान कर्म रहित सिद्धाय नमः। अर्घम। ओम ह्रीं वामन संस्थान कर्म रहित सिद्धाय नमः। ओम ह्रीं वामन संस्थान कर्म रहित सिद्धाय नमः। ओम ह्रीं वामन संस्थान कर्म रहित सिद्धाय नमः। तालियां। वामन संस्थान कर्म रहित सिद्धाय नमः। ओम ह्रीं वामन संस्थान कर्म रहित सिद्धाय नमः। ओम ह्रीं वामन संस्थान कर्म रहित सिद्धाय नमः। ओम ह्रीं वामन संस्थान। ओम ह्रीं वामन संस्थान कर्म रहित। ओम ह्रीं वामन संस्थान कर्म रहित सिद्धाय नमः। ओम ह्रीं हुंडक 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 संस्थान कर्म रहित सिद्धाय नमः। ओम ह्रीं मुंडक संस्थान कर्म रहित सिद्धाय नमः। ओम ह्रीं मुंडक संस्थान कर्म रहित सिद्धाय नमः। ओम ह्रीं मुंडक संस्थान कर्म। ओम ह्रीं मुंडक संस्थान कर्म रहित। ओम ह्रीं मुंडक संस्थान कर्म रहित सिद्धाय नमः। ओम ह्रीं औदारिक शरीरांगोपांग कर्म रहित सिद्धाय नमः। ओम ह्रीं औदारिक शरीरांगोपांग कर्म रहित सिद्धाय नमः। औदारिक शरीरांगोपांग कर्म रहित सिद्धाय नमः। ओम ह्रीं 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 औदारिक शरीरांगोपांग ओम ह्रीं शरीर औदारिक शरीरांगोपांग कर्म रहित सिद्धाय नमः। ओम ह्रीं औदारिक शरीरांगोपांग कर्म रहित सिद्धाय नमः। ओम ह्रीं वैक्रिक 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 शरीरांगोपांग कर्म रहित सिद्धाय। ओम ह्रीं वैक्रिक शरीरांगोपांग कर्म रहित सिद्धाय नमः। आपको अर्थ आया ना आए इतना तो पता है भगवान का नाम है, और नमः का भाव जगाते रहो, तुम्हारे लिए आनंद भी आएगा और कर्म भी जड़ेगा। ओम ह्रीं महारक शरीरांगोपांग कर्म रहित सिद्धाय नमः। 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 ओम ह्रीं महारक शरीरांगोपांग कर्म रहित सिद्धाय। ओम ह्रीं महारक शरीरांगोपांग कर्म रहित सिद्धाय नमः। ओम ह्रीं वज्र। देखिए अब सहनन किसको बोलते हैं? सहनन कहलाता हड्डी के बंधन विशेष को। हमारे यहाँ आगम में 6 प्रकार के सहनन है, जिसमें सबसे पहला सहनन है वज्र वृषभ नाराज सहनन, यानी जिसकी हड्डियाँ वज्र की हो, उसके ऊपर वृषभ यानी एक प्रकार का कवर हो। जैसे आपको 2 पाइप जोड़ते हैं ना, तो उसके ऊपर क्या होता है, सॉकेट होता है, तो ऐसा लगाओ तो कवर भी वज्र का, वृषभ हो, और नाराज बोलते हैं बंधन विशेष को, हड्डियों के बंधन को, ऐसे बंधन को नाराज बोलते हैं जो सांकल की तरह हो। पुराने ज़माने के दरवाजे ऐसे मिलते हैं, ऐसे मुँह, तो जो हड्डी वज्रमय हो, जिसमें नाराज हो और ऊपर से कवर हो, इसको बोलते हैं वज्र वृषभ नाराज। जिसमें कवर ना हो उसको बोलते हैं वज्र नाराज। जो हड्डियाँ वज्र की हो बिना कवर की हो उसको बोलते हैं नाराज सहनन। फिर जो आधा हो गया उसको बोलते हैं अर्ध नाराज सहनन। फिर कीलक यानी कीलक, ऐसे एक दूसरे कील की तरह, वर्तमान में ऐसे ही ज़्यादा है। और संप्राप्ता सिपाट का सहनन, जिसमें हड्डियों में बंधन विशेष नहीं हो, केवल नसों से बंधी हो, जैसे सांप आदि होते हैं, उसको बोलते हैं असंप्राप्ता सिपाट का सहनन। चलिए, ओम ह्रीं वज्र वृषभ नारासन नाम कर्म रहित। ओम ह्रीं वज्र वृषभ नारासन कर्म रहित सिद्धाय नमः। ओम ह्रीं वज्र वृषभ नारासन कर्म रहित सिद्धाय नमः। ओम ह्रीं वज्र वृषभ नारासन कर्म रहित सिद्धाय नमः। ओम ह्रीं वज्र वृषभ नारासन कर्म रहित सिद्धाय नमः। ओम ह्रीं वज्र वृषभ नारासन कर्म रहित सिद्धाय नमः। ओम ह्रीं वज्र वृषभ नारासन कर्म रहित सिद्धाय नमः। ओम ह्रीं वज्र वृषभ नारासन कर्म रहित सिद्धाय नमः। ओम ह्रीं वज्र वृषभ नारासन कर्म रहित सिद्धाय नमः। ओम ह्रीं वज्र वृषभ नारासन कर्म रहित सिद्धाय नमः। ओम ह्रीं वज्र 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 नारासन कर्म रहित सिद्धाय नमः। नाराज सहनन कर्म रहित सिद्धाय नमः। ओम ह्रीं वज्र नाराज सहनन कर्म रहित सिद्धाय नमः। ओम ह्रीं वज्र नाराज सहनन कर्म रहित सिद्धाय नमः। ओम ह्रीं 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 नाराज सहनन कर्म रहित सिद्धाय नमः। ओम ॐ ह्रीं नारासनन कर्म रहित सिद्धाय नमः। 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 ॐ ह्रीं अर्धनारासनन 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 कर्म रहित सिद्धाय नमः। ॐ ह्रीं कीलक्षण नाम कर्म रहिताय नमः। ॐ ह्रीं कीलक्षण नाम कर्म रहिताय नमः। ॐ ह्रीं कीलक्षणन नाम कर्म रहिताय नमः। ॐ ह्रीं कीलक्षणन नाम कर्म रहिताय नमः। ॐ ह्रीं कीलक्षण नाम कर्म रहिताय नमः। ॐ ह्रीं कीलक्षण नाम कर्म रहिताय नमः। ॐ ह्रीं कीलक्षणन नाम कर्म रहिताय नमः। ॐ ह्रीं कीलक्षणन नाम कर्म रहिताय नमः। ॐ ह्रीं कीलक्षण नाम कर्म रहिताय नमः। ॐ ह्रीं संप्राप्ता से पाटका सन नाम कर्म रहिताय नमः। ॐ ह्रीं संप्राप्ता से पाटका सन नाम कर्म रहिताय नमः। ॐ ह्रीं असंप्राप्ता से प्राटिका सन नाम कर्म रहिताय नमः। ॐ ह्रीं असंप्राप्ता से प्राटिका सन नाम कर्म रहिताय नमः। ॐ ह्रीं संप्राप्ता से पाटका सन नाम कर्म रहिताय नमः। ॐ ह्रीं संप्राप्ता से पाटका सन नाम कर्म रहिताय नमः। देखिए, नाम कर्म के वजह से सबके शरीर की गंध अलग अलग होती है। समझ गए, ये गंध नाम कर्म है। सबका रंग अलग होता है, सबके शरीर का स्पर्श अलग होता है, सबके शरीर का स्वाद अलग होता है। ॐ ह्रीं तिक्तरस्य नाम कर्म रहित सिद्धाय नमः। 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 ॐ ह्रीं तिक्तरस नाम कर्म रहित सिद्धाय नमः। ॐ ह्रीं कट्टुरस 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 नाम ॐ ह्रीं कट्टुरस नाम ॐ ह्रीं कटुरस नाम कर्म रहित सिद्धाय नमः। ॐ ह्रीं कथाय रस नाम कर्म रहित सिद्धाय नमः। ॐ ह्रीं कथाय रस नाम कर्म रहित सिद्धाय नमः। ॐ ह्रीं कसाय रस नाम कर्म रहित सिद्धाय नमः। ॐ ह्रीं कसाय रस नाम कर्म रहित सिद्धाय नमः। ॐ ह्रीं कसाय रस नाम कर्म रहित सिद्धाय नमः। ॐ ह्रीं कसाय रस नाम कर्म रहित सिद्धाय नमः। ॐ ह्रीं कसाय रस नाम कर्म रहित सिद्धाय नमः। ॐ ह्रीं कसाय रस नाम कर्म रहित सिद्धाय नमः। ॐ ह्रीं कसाय रस नाम कर्म रहित सिद्धाय नमः। ॐ ह्रीं अम्लरस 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 नाम कर्म रहित सिद्धाय। ॐ ह्रीं अम्लरस नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं मधुर रसनाम कर्म रहित सिद्धाय नमः। ओम ह्रीं मधुर रसनाम कर्म रहित सिद्धाय नमः। ओम ह्रीं मृदु स्पर्श नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं मृदु स्पर्श नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं मधुर रसनाम कर्म रहित सिद्धाय नमः। ओम ह्रीं मधुर रसनाम कर्म रहित सिद्धाय नमः। ओम ह्रीं मृदु स्पर्श नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं मृदु स्पर्श नाम कर्म रहित सिद्धाय। ओम ह्रीं मधुर रस नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं मृदु स्पर्श नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं मृदु स्पर्श नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं मृदु स्पर्श नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं मृदु स्पर्श नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं मृदु स्पर्श नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं मृदु स्पर्श नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं मृदु स्पर्श नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं मृदु स्पर्श नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं मृदु स्पर्श नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं कर्कश स्पर्श नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं कर्कश स्पर्श नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं कर्कश स्पर्श नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं कर्कश स्पर्श नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं कर्कश स्पर्श नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं कर्कश स्पर्श नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं कर्कश स्पर्श नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं कर्कश स्पर्श नाम। ओम ह्रीं कर्कश स्पर्श नाम कर्म रहित सिद्धाय नमः। देखिए गैर सोले वाले मर्यादा रखिए, सोले वाले जाइए, गैर सोले वाले नीचे। ओम ह्रीं गुरु स्पर्श नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं गुरु स्पर्श नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं गुरु स्पर्श नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं गुरु स्पर्श नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं गुरु स्पर्श नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं गुरु स्पर्श नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं गुरु स्पर्श नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं गुरु स्पर्श नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं गुरु स्पर्श नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं लघु स्पर्श नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं लघु स्पर्श नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं लघु स्पर्श नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं लघु स्पर्श नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं लघु स्पर्श नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं लघु स्पर्श नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं लघु स्पर्श नाम लघु स्पर्श नाम। ओम ह्रीं लघु स्पर्श नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं लघु स्पर्श नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं शीत स्पर्श नाम सिद्धाय नमः कर्म रहित सिद्धाय नमः। ओम ह्रीं शीत स्पर्श नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं शीत स्पर्श नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं शीत स्पर्श नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं शीत स्पर्श नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं शीत स्पर्श नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं शीत स्पर्श नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं शीत स्पर्श नाम कर्म रहित सिद्धाय। ओम ह्रीं शीत स्पर्श नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं उष्ण स्पर्श नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं उष्ण स्पर्श नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं उष्ण स्पर्श नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं उष्ण स्पर्श नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं उष्ण स्पर्श नाम कर्म रहित सिद्धाय। जिनका अग्रु लघु नाम कर्म अच्छा होता उनके शरीर के धातु उपधातु सब संतुलित होते हैं। उपघात नाम कर्म का उदय होने से आपका शरीर ही आपको नुकसान करने लगता है, यानी आपकी अंदर की इम्यूनिटी वीक होती। और परघात नाम कर्म एक ऐसा कर्म है जिससे आप अपने ऊपर हमला करने वाले विषाणुओं से लड़ सकते हैं, यानी इम्यूनिटी आपका स्ट्रांग होता है। ये सारा नाम कर्म का खेल है, तो हम इन्हीं का अर्घ चढ़ा रहे हैं। ओम ह्रीम हो गया, अगले को हो गया था ना। अर्घ चढ़ाना है। ओम ह्रीं रघुनाम कर्म रहित सिद्धाय नमः। ओम ह्रीं उपघात नाम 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 कर्म रहित सिद्धाय नमः। व्यवस्था बना दो। ओम ह्रीं परघात नाम कर्म रहित सिद्धाय नमः। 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 ओम ह्रीं आतप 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 नाम कर्म रहित सिद्धाय नमः। ये आतप नाम कर्म एक इंद्रियों में होता है, सूरज आदि में, जिसका मूल ठंडा और प्रभा गर्म हो उसको बोलते आतप। सूरज मूल में ठंडा, उसका तेज गर्म है। ओम ह्रीं आतप नाम कर्म रहित सिद्धाय नमः। और उद्योत जिसका मूल भी ठंडा प्रकाश भी ठंडा, जैसे चंद्रमा, ये तिर्यंचों को होता है। ओम ह्रीं उद्योत नाम कर्म रहित सिद्धाय नमः। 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 हमारी श्वास भी कर्म के कारण है। ओम ह्रीं श्वासोच्छ्वास नाम कर्म रहित सिद्धाय नमः। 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 ओम ह्रीं प्रशस्त विहायो गति नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं प्रशस्त विहायो गति नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं प्रशस्त विहायो गति नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं प्रशस्त विहायो गति नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं प्रशस्त विहायो गति नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं प्रशस्त विहायो गति नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं प्रशस्त विहायो गति नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं प्रशस्त विहायो गति नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं प्रशस्त विहायो गति नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं प्रशस्त विहायो गति नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं प्रशस्त विहायो गति नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं अपरस्त विहायो गति नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं अप्रशस्त विहायो गति नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं प्रशस्त विहायो गति नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं प्रशस्त विहायो गति नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं अप्रशस्त विहायो गति नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं अप्रशस्त विहायो गति नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं अप्रशस्त विहायो गति नाम कर्म रहित सिद्धाय नमः। ओम ह्रीं तृष्णाम कर्म रहित सिद्धाय नमः। ओम ह्रीं तृष्णाम कर्म रहित सिद्धाय नमः। ओम ह्रीं तृष्णाम कर्म रहित सिद्धाय नमः। ह्रीं ह्रीं नाम कर्म रहित सिद्धाय नमः। ॐ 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 ह्रीं नाम ॐ ह्रीं नाम कर्म रहित सिद्धाय नमः। ॐ ह्रीं स्थावर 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 नाम कर्म रहित सिद्धाय नमः। ॐ ह्रीं बादर नाम। बादर नाम ऐसा कर्म है जो हमारे शरीर को स्थूलता प्रदान करता है, जिससे हम बाधित होते हैं और बाधा पहुंचाते हैं। और सूक्ष्म नाम कर्म एकेंद्रियों का होता है, कुछ एकेंद्रियों का, जो न बाधित होते न बाधा पहुंचाते हैं। चलिए, ॐ ह्रीं बादर नाम कर्म रहित सिद्धाय नमः। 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 ॐ ह्रीं सूक्ष्म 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 नाम कर्म रहित सिद्धाय नमः। ॐ ह्रीं पर्याप्ति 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 नाम कर्म रहित सिद्धाय नमः। ॐ ह्रीं अपर्याप्ति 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 नाम कर्म रहित सिद्धाय नमः। ॐ ह्रीं प्रत्येक शरीर नाम कर्म रहित सिद्धाय नमः। ॐ ह्रीं प्रत्येक शरीर नाम कर्म रहित सिद्धाय नमः। ॐ ह्रीं प्रत्येक शरीर नाम कर्म रहित सिद्धाय नमः। ॐ ह्रीं प्रत्येक शरीर नाम कर्म रहित सिद्धाय नमः। ॐ ह्रीं प्रत्येक शरीर नाम कर्म रहित सिद्धाय नमः। ॐ ह्रीं प्रत्येक शरीर नाम कर्म रहित।